विद्या की प्राप्ति के लिए शुक्राचार्य का तपस्यारत होना तथा देवताओं द्वारा दैत्यों पर आक्रमण और शुक्राचार्य की माता द्वारा दैत्यों की रक्षा और इंद्र तथा विष्णु को संज्ञा शून्य कर देना, भगवान विष्णु द्वारा शुक्र माता का वध। श्री व्यास उवाच तथागतेषु देवेषु काव्यतान् प्रत्युवाचः ब्रह्मणा पूर्वमुक्तं यत् शृणुत्वं दानवोत्तमा विष्णुदैत्यवदे युक्तो अनिष्यति जनार्दनः वाराहरूपं संस्थाय हिरण्याचो यथा हता यथा नृसिंहरूपेण हिरण्याकशिपो हतः तथा सर्वाङ्कितोत्साहो अनिष्यति न चान्यथा न मे मन्त्रबलं सम्यक् प्रतिभाति यथा हरिं जेतुं योऽयं समर्थास्थ मया त्राता सुरानथा तस्मात् कालं प्रतीक्षत्वं कियन्तं दानवोत्तमाः अहमद्य महादेवं मन्त्रार्थं प्रवजामि मे प्राप्य मन्त्रान् महादेवात् आगमिष्यामि साम्प्रतं युष्माभ्यं तान् प्रदास्यामि यथार्थं दानवोत्तमाः श्रीदैत्य उवाच पराजिता कथं स्थातुं पृथिव्यां मुनिसत्तमा शक्ताभावोऽप्यबला तावत् तावत्कालं प्रतीक्षुतं निहता बलिना सर्वे केचित् सृष्टा च दानवाः नादयुक्ताश्च सङ्ग्रामे स्थातुमेवं सुकावः श्रीशुक्र उवाच यावदहं मन्त्रविद्याम् आनेष्यामि शङ्करात् तावद्भवद्विष्ठातव्यं तपोयुक्ते समान्विते सामदानादया प्रोक्ता विद्वद्भिः समयोचिताः देशकालं वलं वीर्ये ज्ञात्वा शक्तिं बलं बुधे सेवात् समये कार्या शत्रूणां शुभकाम्यया स्वशक्त्युपचये काले हन्तु व्यास्ते मनीषिभिः तदद्य विनयं कृत्वा साम्यपूर्वं चले न वे तिष्ठत्वं स्वानिकेतेषु मदागमनकाङ्क्षया प्राप्य मन्त्रान् महादेवात् आगमिष्यामि दानवाः युध्यामहे पुनर्देवान् मन्त्रमस्थाय वेवलम् इति उक्त्वा तभृगोतेभ्यो जगामाकृतनिश्चयः महादेवं महाराज मन्त्रार्थं मुनिसत्तमः दानवा प्रेषयामासु प्रह्लादं सुरसन्निधो सत्यवादिनमव्यग्रं सुराणां प्रत्ययापदम् प्रह्लादस्तु सुरान् प्राह प्रसयावनतो नृपः असुरे सहिता तत्र वचनं नम्रतायुतं न्यस्तशास्ता वयं सर्वे निसन्नाः तथैव च देवास्तापश्चरिष्याम संवृतावल्कलेयुताः प्रह्लादस्य वचा श्रुत्वा सत्याभिव्याहृतं तु तात् ततो देवा निवर्तन्त विज्वरमुद्धिताश्च ते न्यस्तशस्त्रेषु दैत्येषु विनिवृत्तान्त सदासुरा विश्रब्दा स्वगृहान् गत्वा क्रीडासक्ता सुसंस्थिताः दैत्यादम्बं समालभ्य तापसातपि संयुताः कश्यपाश्रमेवासं चक्रुकाव्यागमेच्छया काव्यो गत्वात कैलासं महादेवं प्रणम्य च उवाच विभुना पृष्टा किं ते कार्यमिति प्रभु मन्त्रिणा चाम्यहं देव येन न सन्ति बृहस्पतो पराजयाय देवानाम् असुराणां जयाय च श्रीव्यास उवाच तच्छ्रुत्वा वचनं तस्य सर्वज्ञ शङ्कर शिवः चिन्तयामास मनसा किं कर्तव्यं मता परं सुरेषु द्रोहविद्यासु मन्त्रार्थमिह साम्प्रतं प्राप्ता काव्यो गुरुस्तेषां दैत्यानां विजयाय च रक्षणीया मया देवा इति सञ्चिन्त्य शङ्करः दुष्करं व्रतमत्युग्रं तं वाच महेश्वरं पूर्णं वर्षसहस्रं तु कर्णधूममवाक्षिरा यदि पाशसि भद्रं ते ततो मन्त्रा न वाप्स्यसि इति उक्तो सौ प्रणम्येषं बाणमित्याबिद्वतः
व्रतं चराम्यहं देव त्वया ज्ञप्तः सुरेश्वरा श्रीव्यास उवाच इति उक्त्वा शङ्करं काव्यं चकार व्रतमुत्तमं धूमपानरता शान्तो मन्त्रार्थं कृतनिश्चयः ततो देवा परिज्ञाय काव्यं व्रतरतं तदा दैत्यान्तं वरदाश्चैव बभूवो मन्त्र तत्परा विचार्य मनसा सर्वे सङ्ग्रामद्योदता निपा ययुधृतायुधास्तत्र यत्र ते दानवोत्तमाः तान् गतान् समीक्षाथ सायुधान् दंसिता तथा आसंस्ते भयसंविघ्ना दैत्या देवान् समन्ततः उत्पेतु सहसा ते वे सन्नदान् भयकर्षिता अब्रुवन् वचनं तथ्यम् ते देवान् बलितर्पिताम् न्यस्तशस्त्रे भयवते आचार्ये प्रथमास्थिते दत्त्वा भयं पुरा देवाः सम्प्राप्तो नो जिगांसया सत्यं वक्व गतं देवा धर्मश्च श्रुतिनोदितः न्यस्तशास्त्राणहन्तव्या नीताश्च शरणं गताः श्रीदेव उवाच भवद्भिः प्रेषितः काव्यो मन्त्रार्थं कुहकेन च तपो ज्ञातं ययुष्माकं तेन युध्याम एव हि सज्जा भवन्तु युद्धाय संरब्धः शस्त्रपाणयः शस्त्रुचित्रेण हन्तव्य एष धर्मः सनातनः श्रीव्यास उवाच तच्छ्रुत्वा वचनं देत्या विचार्य च परस्परं पलायना परा सर्वे निर्गता भयविह्वलाः शरणं दानवा जग्मो भीतास्ते काव्यमातरं दृष्ट्वा तानतिसन्तप्ता न भयं च ददावथा श्रीकाव्यमाता उवाच न भेतव्यं न भेतव्यं भयं त्यजत दानवाः मत्सन्निधो व्रतमान् न भीमावितुमर्हति तच्छ्रुत्वा वचनं देत्या स्थिता तत्र गतव्यथा निरायुधा सम्भ्रन्ता तत्राश्रमवरेसुरा देवा तान् विद्रुतान् वीक्ष दानवास्ते पदानुगाः अभिजग्मु प्रहासे तान् अविचार्य बलाबलम् तत्रागता सुरा सर्वे हन्तुं देत्यान् समुद्यताः वारिता काव्यमात्रेऽपि जग्नुस्तानाश्रमस्थितान् अन्यमानान् सुरे दृष्ट्वा काव्यमातातिवेपिता उवाच सर्वान् सन्निद्रां तपसा वे करोम्यहम् इति उक्त्वा प्रेरिता निद्रा तानागत्यापपात च सेन्द्रा निद्रावसंयाता देवामूकवदास्थिता इन्द्रं निद्राजितं दृष्ट्वा दीनं विष्णुरभासत मां त्वं प्रविशवद्रं ते नयि त्वां तासुरोत्तम एवमुक्ता ततो विष्णुं प्रविवेश पुरन्दरः निर्भयो गतनिश्चित्र बभूवा हरिरक्षितः रक्षितं हरिणा दृष्ट्वा चक्रं तत्र गताव्यथं काव्यमाता तथा क्रुद्धा वचनं तेदमब्रवीत् भगवस्त्वां भक्षयामि स विष्णुं वै तपोबलात् पश्यतां सर्वदेवानां ईदृशं मे तपोबलम् श्रीव्यास उवाच इति युक्तो तु तया देवो विष्णुवन्द्रो योगविद्यया अभिभूतो महात्मानो स्तब्धोतो सम्बभूवतो विस्मितास्तु तदा देव दृष्ट्वा तावतिवादितो चक्रो किल किला शब्दं ततस्ते दीनमानसा रोषमानान् सुरान् दृष्ट्वा विष्णुं प्राहसते पते विशेषेणाभिभूतोऽस्मि त्वत्तोऽहं मधुसूदन जयेनां तरसा विष्णो यावत्नो न देहेत् प्रभु तपसा दर्पितां दुष्टां मां विचारय माधव इति युक्तो भगवान् विष्णो चक्रेण प्रथितेन च चक्रं सस्मार तरसा त्रीणां त्यक्त्वाद माधव स्मितमात्रं तु सम्प्रातं चक्रं विष्णुवशानुगं तदार चाकरे क्रुद्धो वदार्थं शक्रनोदित गृहीत्वा तत्करे चक्रं शिरश्चिच्छेदरं हसा हतां दृष्ट्वा तु तां शत्रो
कुदितश्चा भवत्तदा देवास्तादेव संतुष्टा हरिं जय जयेति च तुष्टुरुर्मुदिता सर्वे संजाता विगतज्वरा इन्द्रविष्णोतु संजातो तच्छणादृद्दयाव्यथो स्त्रीवधा च कामानो तु भृगो शापं दुरत्ययम् ॐ श्रीमद्देवी भागवते महापुराणे अष्टादश साहस्यां संहितायां चतुर्थ स्कंधे शुक्रमातुर वर वर्णनम नामेकादशोऽध्यायः संपूर्णम्।